बृहस्पते विपरिरापो अरदया बृहस्पते अत्यतर्यो अर्हाद्यमध्यवादिकृतो मज्जनेषु यद्येदयच्छव सरतप्रजात तदस्मासु द्रवेणन्देहि चत्र मानस्तेनेभ्यो ये अभिद्रहस्पते निरामिणो रिपवोन्नेषु जागृधुः आदेवानामोह देविव्रयो हृदि बृहस्पतेन परस्तां नो विदुः विश्वेभ्यो हित्वा भुवनेभ्यस्पृत्वष्टा नत्सां नस्सां नः कविः सरोणचिद्रोणया ब्रह्मणस्पतिर्द्रोहो हन्ता महर्तस्य धर्तरी तव श्रिये व्यजिहित पर्वतो गवाङ्गोत्रमुदसृजो यदङ्गिरः इन्द्रेण द्विजातमतापरीवृतं बृहस्पते निरपामौभ्यो अर्णवम् ब्रह्मणस्पते त्वमस्यन्ता सूक्तस्य बोधितनो यञ्जन्वा विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेम विदथे सुवीराः ते माम विड्ढि प्रब्रूति य ईशीशे यावीदे मनवया महागिरा यथा नो मीड्वांस्तव ते सखा तव बृहस्पते तीशधस्तोतनो मतिं योनन्त्वान्न मन्योजो सोता दर्दरमञ्जना शम्भराणिवि राजा वयदच्युता ब्रह्मणस्पतिराचावि शत्वसो मन्दं विपर्वत तद्देवानां देवतमायकर्त्वमश्रत्नन्द्रुळाव्रदन्तवीडिता उद्गा आयदभिनद्ब्रह्मणा बलमुहत्तमो व्यचक्षयत् स्वाहा अस्मास्यमवदं ब्रह्मणस्पतिरमधोधारमभियमोजसा द्रोणत तमेव विश्वे पपिरे स्वरदृशो बहुसा कंसी सिचुरुत्समुद्रिणाम् सनाता काचित् भुवना भवीत्वामाद्विशरथिर्द्रो वरन्तवः अयतन्ताचरतो अन्यदन्यदित्याचकार वयुना ब्रह्मणस्पति अभिनक्षन्तो अभियेतमानुषन्निरम्पणीनां वरमङ्गुहाहितम् ते विद्वांसः प्रतिरक्षान् रोता पुनर्यत उ आयन्ददीराविशाम् वृतावानः प्रतिरक्षानृता पुनरात आदत्तो कवयो महस्पतः ते बाहुभ्यान्तमिदमग्निमश्म निरकिष्यो अस्य रणो जहुर्हितम् मृतज्येन क्षिप्रेण ब्रह्मणस्पतिर्यत्र वष्टिप्रदश्नोति तन्वना तस्य साध्वीर्षवो याभिरस्य निरक्षसो दृशये कर्णो योनयः प्रसन्नयस्य वीनयः पुरोहितस्तदुष्टु तस्य युधि ब्रह्मणस्पतिः चाक्ष्मो यद्वाजं भरते मतीधनादिसूर्यस्तपतितप्यदुर्वृथा विभो प्रभो प्रथमं मे हनावदो बृहस्पते सुविदत्राणि राध्या इमा सातानि वेन्यस्य वाजिनो येन जना उभये भुञ्जते विशाः यो वरे वृजने विश्वथाभिपुर्महामूरणवश्यवसा ववक्षीथा स देवो देवान् प्रदीपव्रते पृथु विश्वे परिभूर्ब्रह्मणस्पतिः विश्वं सत्यं भगवानायुवोरदा पश्चन प्रमीनन्द्यं व्रतं वाम् अच्छेन्द्रा ब्रह्मणस्पति हविर्नोन्नयुजे वाजिना जिगातम् उताशिष्ठा अनुशृण्वन्ति बह्न यत्सभेयो विप्रो भरते मतीधना वीडुद्वेषा अनुवश ऋणमा तदिस्सह वाजी समिथे ब्रह्मणस्पतिः ब्रह्मणस्पतेरभवद्यथा वचो सत्यो मन्यर्महि कर्मा करिष्यतः योगा उदाचत्स दिवे विचा भजन्महि वरीतिश्चवसा सरत्पृथक् ब्रह्मणस्पते सुयमस्य विश्वहारायस्यामरथ्यो ओ वयस्पदः वीरेषु वीरां उपबृङ्गिनस्वयदीशानो ब्रह्मणा वेशी मे हवम् ब्रह्मणस्पते तुमस्यन्ता सूक्तस्य बोधितनो यञ्जन्वा विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेम विदते सुवीराः इन्धानो अग्निं वनवद्मनुष्यतः कृतं ब्रह्मा शूशवद्रातः व्य इत जातेन जातमतिसप्रसरधृते यय्युजं गृणुते ब्रह्मणस्पतिः वीरेभिरवीरान् वनवद्वनश्यतो गोवीरयं पप्रथद्बोधः तत्मना लोकं च तस्य तनोयं च वर्धते यय्युजं गृणुते ब्रह्मणस्पतिः दुर्दक्षोदश्मी वावृघायतो वृषे बभद्रीयरविवष्ट्यो जसा अग्नेरिव प्रसेतिर्नाहवरत वेय्युजं गृणुते ब्रह्मणस्पतिः अर्षन्ति दिव्या असश्चदस्य सत्त्वः प्रथमो गोषो गच्छति अनिवृष्टदविशर्हन्त्यो सायं गृणते ब्रह्मणस्पतिः तस्मा इद्विश्वे धुनयन्त सिन्धवोच्छिद्रा शर्म दधिरे पुरूणि
देवानां सुम्ने सुभगस्त एतते यय्ययुजं कृणुते ब्रह्मणस्पतिः रुचिरिच्छंसो वनवद्वनुष्यतो देवयनिदिते वयन्तमभ्यसत सुप्रावीर्वन्वत्पृत्सुदष्टरं यज्वे जयज्योर्विभजाति भोजनम् यजस्वीरप्रवीहिमनायतो भद्रं मनः कृणुष्व वृत्रतूर्ये हविष्कृणुष्व सुभगो यथा स ते ब्रह्मणस्पतेरव आवृणीमहे सैज्जनेन सविशास जन्मो नासपुत्रैर्वाजं भरते धनाद्रभिः देवानां यः पितरमा विवासरश्रद्धामो न हविषा ब्रह्मणस्पतिम् यो अस्मै हव्यैर्घृतवद्भिरविधत्रतं प्राचान यदि ब्रह्मणस्पतिः उरुष्यति मौह सोरक्षतीरिशो ॐ होश्चिदस्मा उरुचक्रिरद्भूतः समुज्जेष्ठन्नमोसा हविर्भिस्तुषेवं ब्रह्मणस्पतिं गृणीषे इन्द्रं श्लोको महिदेव्यस्य रक्तयो ब्रह्मणो देवकृतस्य राजा इयं वां ब्रह्मणस्पते सुवृक्तिर्ब्रह्मेन्द्राय वज्रिणे अकारी अविष्टन्दियो जगृतं पुरन्दीर्जस्तमर्यो वनुषामरातीः चत्तो इतश्चत्तां तत्सर्वा भ्रूणान्याऋषि अरायं ब्रह्मणस्पते तीक्ष्णशृङ्गो दृशन्निः अदो यद्दारुप्लवते सिन्धोः पारे अपूरुषम् दधार भस्मदुर्हणो तेन गच्छ परस्तरम् अग्निर्येन विराजति सूर्यो येन विराजति विराज्येन विराजति तेनास्मान् ब्रह्मणस्पते विराजसमिदं कुरु यत्र बाणाः सम्पतन्ति कुमाराविशिखा इव तत्रा नो ब्रह्मणस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु यदेन्द्र ब्रह्मणस्पते विद्रोहं जरामसि प्रजेतानाङ्गरसो द्वेषितान् पात्वंहोसः अयं च गणपते गणेश त्वामाहुर्विप्रदमङ्गवीनां न ऋते त्वद्क्रियते किञ्चनारे महामर्गं मघवञ्चित्रमर्चा अयं मे हस्तो भगवान् अयं मे भगवत्रः अयं मे विश्ववेशजो यो शिवाभिवर्षणः ॐ आतु न इन्द्रक्षमन्तं चित्रं ग्राभौ संरूपाय महाहस्ती दक्षिणेन हितमाहित्वा तु विकूर्मिन्तु विदेष्णन्तु विमघं तु विमात्रमवोभिः न हित्वा शूरदेवानमरता सोदित्सन्तं भीमन्नगां वारयन्ते एतोन्विन्द्रंस्तवामेशानं वस्वस्वराजं न राधो सामर्दिशन्नः प्रस्तोषदुपगासि सच्रवत्साम गीयमानम् अभिराधसा जुगुरत आनो भरदक्षिणेनापि सव्येन प्रमरुषा इन्द्रमानो वसोर्निर्भाक उपक्रमस्वाभरदृशता दृष्णो जनानाम् अदाशुष्टुरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतं सनुहि सद्यो जुवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वशैश्चमक्षूजरन्ते ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनोभिर्व्यवशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हरतासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्वन्यन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयैलयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्तुतोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरों गणादिं पूर्वोच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलिखितं तारेण रचितम् एतत्तमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्द्रूपं बिन्दुरुत्तररूपं नादसन्धानं संविदासन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिरदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारणं हृदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः एतदर्वशीर्षंयोदिते सब्रह्मभूयाय कल्पते सर्वविघ्नैर्नवाद्यते सर्वतः सुखमेतते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापन्नाशयति प्रातरधियानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रविञ्जानो अपापो भवति सर्वत्राधियानो पविघ्नो भवति धर्मार्थकां मोक्षं च विन्दति इदमदधीर्षमशिष्याय देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् ययं काममदीते स्वन्तमनेन साधयेत अनेन गणपतिमभिषिञ्चति सवाप्ने भवति चतुर्ध्या मनश्चं जपति स वेद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्गुरैर्यजति स वै श्रवणोपमो भवति यो राजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साज्यसमिद्भिर्यजति तदर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाचत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषद ॐ भद्रं कर्णेभिः शृणुयाम देवाः पश्येमाक्षभिर्यत्राः स्तरेरङ्गैस्तुष्टुवांसस्तनोभिर्व्यवशेमदेवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं कर्वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ विष्णोर्नुकं वीर्याणि प्रवोचय तद्विष्णुस्तवते वीर्येण मृगो न भीमः कूचरोगीरिष्ठाः यस्योरुशदृश विक्रमणेष्वदीक्षयन्ति भुवनानि विश्वा विष्णवे शोषवे तुमन्वाग्दीक्षित उरुगायाय वृष्णे य इदं दीर्घं प्रयातं सदस्थमेको विममे त्रिभिरित्पदेभिः यस्य त्रिपूर्णा मधुना पदान्यक्षीयमाणा स्वधया मदन्ति य उत्त्रिधातु पृथिवीमुदद्यामेको दाधार भुवनानि विश्वा तदस्य प्रेम बाधो अशान्नरो यत्र देवयवो मदन्ति उरुक्रमस्य सैवन्दो रथा विष्णोः पदे परमे मध्व उत्साह वां वास्तुन्युष्मसि गमध्ये यत्र गावो भूरि शृङ्ग अयासाः अत्राहत दुर्गायस्य वृष्णः परमं पदमवभाति भूरि प्रभः पान्तमन्दसोऽधियाय ते महेशूराय विष्णवे चार्चता यासानो निपर्वता नामदाभ्यामस्तस्ततुरर्वो देव साधुना वेषमित्था समरणौषिमीपतोरिन्द्रा विष्णुसुतपावा मुरुष्यति यामर्त्याय प्रतिधीयमानमित्कृशा नोरस्तुरसनमुरुष्यथाः वरदन्ति मय्यस्य वंशन्निमात्रा नयतिरेतसे भुजे
ददाति पुत्रो वरं पदं पितुर्नाम तृतीयमधिरोचने दिवः तत्तदिदस्य पौस्यं गृणीमसीनस्यत्रातुरवृकस्य मीढुषाः यः पारथिवानित्रिभिरुद्विगामभिरुक्रमिष्टोरुगायाय जीवसे वेदस्य क्रमणे स्वर्धरोभिख्याय मर्त्यो पुरण्यदि तृतीयमस्य न किरादश्च देवयश्च न पतयन्तपदतृणाः चतुर्भिः साकन्नपतिञ्च नामभिश्चक्रन्न वृत्तं यदीञर्वी विपत बृहच्छरीरो विमिमानरुक्वभिर्युवा कुमार